ध्वान्तदीपिका आवाहनोपविदिता सर्वानुल्लङ्घ्य चाचन श्रीचक्रराजनिलया श्रीमद्त्रिपुरसुन्दरी श्रीशिवाशिवशक्त्यैक्यरूपिणी ललिताम्बिका वंदे पद्मकरां प्रसन्नवदनां सौभाग्यदां भाग्यदां हस्ताभ्याम् अभयप्रदां मण्डलैर्नानाविधैर्भूषितां भक्ताभीष्टवरप्रदां भैरब्रह्मादिभिस्सेवितां पार्श्वे पङ्कजटङ्कपद्मनिधिर्युक्तां सदा शक्तिभिः आधारजननीं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं पुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्तां शुक्लमाल्यां परां श्रियं भास्करीं त्रिवलयां वरालोहां यशस्विनीं वसुन्धरां तारां हरिणीं हेममालिनीं धनधान्यकरीं सिद्धिं श्रेणसौम्यां शुभप्रदां रूपवेश्वरतानन्दां वरलक्ष्मीं वसुप्रदां शिवां हिरण्यप्राकारां समुद्रतनयां जयां नमामि मङ्गलां देवीं विष्णुवक्षस्थलस्थितां विष्णुवर्तीं प्रसन्नाक्षीं नारायणसमाश्रितां दारिद्र्यध्वंसिनीं देवीं सर्वोपद्रववारिणीं नवदुर्गां महाकालीं ब्रह्मविष्णुशिवात्मिकां त्रिकालज्ञानसम्पन्नां नमामि भुवनेश्वरीं लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गदानेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षरब्धविभवद्ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सर्षितां वन्दे मुकुन्दप्रियां मातर्नमामि कमले कमलायताक्षी श्रीविष्णुर्कमलवासिनी विश्वमातः श्रीरोदने कमलकोमलगर्भगौरी लक्ष्मीप्रसीद सततं समतां शरण्ये